कलावज्ञजीवोद्धरातावतारम् कलाङ्काङ्कतेजोदिकामोदिवक्त्रम् खलानीशवादापनोदारदक्षम् समाधिस्थमूर्तिं भजे ज्ञानदेवम् अलङ्कापुरीरम्यसिंहासनस्थम् पदाम्भोजतेजस्फुरद्दिक्प्रदेशम् विदिन्द्रादिदेवे सदा स्तूयमानम् समाधिस्थमूर्तिं भजे ज्ञानदेवम् गदाशङ्खचक्रादिभिर्भाविताङ्गम् चिदानन्दसौलक्षनाट्यस्वरूपम् यमाद्रष्टवेदाङ्गयोगप्रवीणम् समाधिस्थमूर्तिं भजे ज्ञानदेवम् लुलायस्य वक्त्राश्रुतिं पाठयन्त्यम् प्रतिष्ठानपुर्यासुधीसङ्घसेव्यम् चतुर्वेदतन्त्रेतिहासादिपूर्णम् समाधिस्थमूर्तिं भजे ज्ञानदेवम् सदा पण्ढरीनाथपादाब्जभृङ्गम् निवृत्तीश्वरानुग्रहाप्राप्ततत्त्वम् महेन्द्रायनीतिरभूमो वसन्तम् समाधिस्थमूर्तिं भजे ज्ञानदेवम् रणे कृष्णविभत्सुसंवादभूतो ऋगीतार्थबोधाय ज्ञानेश्वरी वै कृतिर्निर्मितायेन च प्राप्युत्योक्त्यम् समाधिस्थमूर्तिं भजे ज्ञानदेवम् चिराभ्याससंयोगसिद्धेर्बलाढ्यो बृहद्व्याघ्रशाही महान्ताङ्गदेव निरीक्षाग्र्यकुड्यागतौ वीतगर्व समाधिस्थमूर्तिं भजे ज्ञानदेवम् क्वचित्तीर्थयात्रानिश्रेणेति नीत्वा स्वसंवेदतत्त्वं न जानासि विष्णो ततः प्रेषितखे चरनामदेव समाधिस्थमूर्तिं भजे ज्ञानदेव समाधिस्थमूर्तिं भजे ज्ञानदेवम् समाधिस्थमूर्तिं भजे ज्ञानदेवम्।